अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः अंगोलादेशस्य नेशनल असेम्ब्ली इत्यत्र राष्ट्रियसभायां सम्बोधनम् अद्य भारतीयसमुदायेन समं समुपवेशने अथ स्वागतसमारोहे अपि भवेत् राष्ट्रपतेः सहभागिता। बिहार राज्ये द्वितीय चरणाय निर्वाचनं श्वः स्यात् आयोजितम्। 20 जनपदानां 22,000 विधानसभासनेषु भविष्यति मतदानम्। अद्य सर्वेषु अपि मतदानकेन्द्रेषु प्राप्नुयात् मतदानायोजने संलग्नं दलम्। भूमिभागं गृहीत्वा वृत्तिप्रदानपरे प्रवञ्चनाप्रकरणे दिल्लीस्थितः न्यायालयः अद्य कर्तुं शक्नोति आरोपनिर्धारणम्। लालू यादवस्य परिवाराय समस्यासंवर्धकं दिनम्। दिल्ली नगरनिगमस्य उपनिर्वाचनमभिलक्ष्य दिल्ल्यां सजवं जायमानं राजनीतिपरं कार्याचरणम्। बीजेपी, आम आदमी पार्टी, कांग्रेस दलैः च घोषिताः निज निज प्रत्याशिनः। नामाङ्कनार्थमस्ति अद्य अन्तिमं दिनम्। अन्ते तावत् क्रिकेट क्रीडायाः इतिहासे रचितं गतं नवं कीर्तिमानम्। फर्स्ट क्लास क्रिकेट इति स्पर्धाक्रमे आकाश चौधरी अनुक्रमम् अर्जितवान् 8 षट्कम्। 11 कन्दुकेषु अर्धशतकं समर्ज्य स्थापितवान् नवम् अधिमानम्। साम्प्रतं वार्ताः विस्तरेण। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अफ्रीका देशानां यात्रायां गता अस्ति। स्वीय राजकीय यात्रायाः प्रथमे क्रमे असौ अंगोलादेशस्य लुआण्डा नगरं प्राप्तवती। तत्र नगरे राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः अंगोलादेशस्य नेशनल असेम्ब्ली इत्यत्र राष्ट्रियसभायां सम्बोधनं समाचर्येत। सममेव राष्ट्रपतिः भारतीयसमुदायेन समं समुपवेशने अथ स्वागतसमारोहे अपि सहभागितां समाचरेत्। अवधेयं यत् भारत-अफ्रीका देशानां मध्ये द्विपक्षीयं सहयोगं संवर्धयितुं राष्ट्रपतिवर्यायाः एषा यात्रा महत्वपूर्णा कथ्यमाना अस्ति। अंगोलादेशस्य एतस्यां यात्रायां राष्ट्रपतिना समं जलशक्ति रेलराज्यमन्त्रिणौ संसत्सदस्यः प्रभुभाई नागरभाई वसावा अथ श्रीमती डीके अरुणाः अपि उपस्थिताः सन्ति। स्वीयाम् एतां यात्राम् अभिलक्ष्य राष्ट्रपतिवर्या कथितवती यत् भारत-अंगोलादेशयोः मध्ये सहभागिता मिथः विश्वाससम्मानयोः अथ उभयोः देशयोः समृद्धेः समन्वितदृष्टिकोणे आधारिता अस्ति। राष्ट्रपतिना इतोपि कथितं यत् अंगोलादेशः भारतस्य ऊर्जा सुरक्षायां महत्वपूर्णां भूमिकां निभालयति। तत्रैव अंगोलादेशे राष्ट्रपतिपदासीनायै द्रौपदी मुर्मुवर्यायै सैन्यसम्माननमपि प्रदत्तं गतम्। अथ तदीयसम्माने अंगोलादेशस्य राष्ट्रपतिद्वारा तत्रत्ये राष्ट्रपतिभवने भोजस्य अपि आयोजनं समाचरितं गतम्, यत्र भारतस्य राष्ट्रपतिवर्या सहभागितां समाचरितवती। निर्वाचनवार्तायां तत्र बिहार विधानसभा निर्वाचनार्थं क्रियमाणं द्वितीयम् अन्तिमं च प्रचाराभियानं ह्यः अवसितं गतम्। तावत् अधुना 20 जनपदानां 22,100 आसनेषु श्वः मतदानं भवेत् इति। तदनु मतगणना अस्य मासस्य 14 दिनाङ्के निर्धारिता अस्ति। अवधातव्यमस्ति यत् द्वितीये चरणे एतस्मिन् मगध शाहाबाद सीमाञ्चलक्षेत्रेभ्यः एनडीए इत्येतस्य दलस्य अथ महासंयुतेः नैकेषां शीर्षनेतॄणां विजयस्य भाग्यनिर्धारणं भविष्यति। अत्र क्रमे मतदानार्थं सर्वाः व्यवस्थाः प्रबन्धनानि च विहितानि सन्ति। तावत् सुरक्षाबलानां 16,500 संख्याकाः सैनिकाः तत्र नियोजिताः भविष्यन्ति। भूमिभागं गृहीत्वा वृत्तिप्रदानपरे प्रवञ्चनाप्रकरणे दिल्लीस्थितः न्यायालयः अद्य आरोपनिर्धारणं कर्तुं शक्नोति। तावत्
एतस्मिन् प्रकरणे लालू यादवस्य परिवाराय समस्या संवर्धकं दिनम् अस्ति इत्यवधेयम्। तत्रैव दिल्ली नगरनिगमस्य उपनिर्वाचनम् अभिलक्ष्य दिल्ल्यां सजवं राजनीतिपरं कार्याचरणं जायमानमस्ति। एतस्मिन् क्रमे बीजेपी, आम आदमी पार्टी, कांग्रेस इत्यादिभिः दलैः निज निज प्रत्याशिनः घोषिताः सन्ति। एतस्मिन् क्रमे नामाङ्कनार्थम् अद्य अन्तिमं दिनमस्ति इत्यवधेयम्। केन्द्रीयः गृहमन्त्री अमित शाहः अद्य नवदिल्ल्याम् ऐषमः कोऑप कुंभ इत्याख्यस्य सम्मेलनस्य शुभारम्भं कुर्यात्। सहकारिता मन्त्रालय पक्षतः आयोज्यमानस्य एतस्य अन्ताराष्ट्रिय सम्मेलनस्य उद्देश्यं सहकारितान्दोलनाय नवं दिशाप्रदानमिति अस्ति। एतस्मिन् सम्मेलने देशविदेशयोः समागताः प्रतिनिधयः, सहकारी संस्थानानां सदस्याः, विशेषज्ञाः, नीतिनिर्मातारः च सम्मिलिताः भवन्ति। तावत् कार्यक्रमे गृहमन्त्री अमित शाहः सहकारी कार्यगते परिष्कार भावनया नवनीतिपरं प्रारूपम् उपस्थापितं कुर्यात्। उत्तराखण्ड राज्यस्य 25तमे स्थापनादिवस्य अवसरे वर्षसम्पूर्त्यवसरे आयोजिते समारोहे प्रधानमन्त्री नरेन्द्र मोदी गतदिने सम्मिलितः अभवत्। एषः रजतजयन्त्यवसरः देहरादून् नगरे संयोजितं गतः। अत्रावसरे प्रधानमन्त्री प्रैषचिटिकाम् अपि प्रकाशितवान्। तदनु प्रधानमन्त्री नरेन्द्र मोदी गौरवशाली अतीत, सशक्त वर्तमान, सुनहरा भविष्य इत्येतस्यापि पुस्तकस्य विमोचनं कृतवान्। अत्र क्रमे प्रधानमन्त्री नरेन्द्र मोदी उत्तराखण्ड राज्यस्य विकाससम्बद्धानां 40,100 राष्ट्रसहस्रकोटिरूप्यकाणां परियोजनानाम् उद्घाटनम् अथ शिलान्यासं कृतवान्। एताः परियोजनाः राज्ये पेयजल, सिंचन, विद्युत् उत्पादन सदृशेषु क्षेत्रेषु सहायकाः भविष्यन्ति इति। एतेन सहैव प्रधानमन्त्री शिक्षोर्जा, नगरीय विकास, खेल, कौशल विकास सदृशान् विषयान् समेत्य नैकासाम् इतोपि परियोजनानां शुभारम्भं कृतवान्। अत्र क्रमे प्रधानमन्त्री प्रोक्तवान् यत् अद्य उत्तराखण्ड राज्ये पर्यटनस्य, संस्कृतेः, स्थानीयोत्पादानां संवर्धनस्य आवश्यकता अस्ति। प्रधानमन्त्री समाश्वासितवान् यत् उत्तराखण्ड राज्यस्य विकासे नैकाः बाधाः समागताः, परं भाजपा इत्येतस्य दलस्य प्रशासनेन सर्वासां समस्यानां समाधानं कौशलेन अथ दक्षपरेण कार्येण समं कृतम्। उत्तराखंड की अब तक की विकास यात्रा में कई रुकावटें आई हैं, लेकिन भाजपा की मजबूत सरकार ने हर बार उन बाधाओं को पार किया और ये सुनिश्चित किया है कि विकास की गति पर ब्रेक न लगे। उत्तराखंड की धामी सरकार ने जिस गंभीरता से यहां समान नागरिक संहिता को लागू किया, वो दूसरे राज्यों के लिए भी मिसाल है। राज्य सरकार ने धर्मांतरण विरोधी कानून और दंगा नियंत्रण कानून जैसे राष्ट्रहित से जुड़े विषयों पर साहसिक नीति अपनाई। प्रदेश में तेजी से उभर रहे जमीन कब्जाने और डेमोग्राफी में बदलाव जैसे संवेदनशील मुद्दे पर भी भाजपा सरकार ठोस कार्रवाई कर रही है। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी उत्तराखण्ड रजत जयन्ती समारोहे आयोजितां प्रदर्शनीमपि उद्घाटितवान्। एषा प्रदर्शनी उत्तराखण्ड राज्यस्य विकासयात्रां, राज्यस्य कला संस्कृतिं च सविशेषं वर्णयति। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः कर्णाटकराज्यस्य श्रवणबेलगोला इत्यत्र स्थले आयोजिते परमपूज्याचार्यस्य 8,100 शान्तिसागर महाराज वर्यस्य स्मरणोत्सवे सहभागितां समाचरितवान्। अत्रावसरे असौ आचार्यवर्यस्य प्रतिमायाः अनावरणं विधाय दिगम्बर परम्परायाः पुनरुद्धारे कृतं तदीयं योगदानं स्मृतवान्। उपराष्ट्रपतिः कथितवान् यत् अहिंसा, अपरिग्रह, अनेकान्तवाद सन्निभाः जैनादर्शाः वर्तमानसमये शान्ति सद्भाव मार्गं प्रदर्शयन्ति।
तत्रैव उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः स्वीये कर्णाटकयात्रावधौ मैसूरुस्थितस्य JSS अकाडेमी इत्येतस्य संस्थानस्य 16 दीक्षान्तसमारोहे सहभागितां समाचरितवान्। समारोहे छात्रान् सम्बोधयन् उपराष्ट्रपतिः नवराष्ट्रियशिक्षानीतिम् अनुशंसितवान् अथ उक्तवान् यत् एतस्याः राष्ट्रियशिक्षानीतेः अन्तर्गतं छात्राः रुच्यनुगुणं विभिन्नानां विषयाणाम् अध्ययनं कर्तुं समर्थाः सञ्जाताः। तत्रैव छात्रान् सम्बोधयन् उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः स्वामी विवेकानन्दस्य उल्लेखं समाचरितवान् अथ छात्रान् कथितवान् यत् ते लक्ष्यावाप्तिपर्यन्तं निरन्तरं परिश्रमं कुर्वन्तु इति। Those who get defeated more times, those who have met more failures in their life, they are becoming stronger and stronger and they achieve unthinkable. For that, what you need is you never stop your hard work. You never stop your movement towards your target. That is what Vivekananda ji has said. Swami Vivekananda said, arise, awake, and stop not till the goal is reached. Goal should be reached at your speed. Then you will never get the Gaya. You will never lose your heart. 93तमस्य वायुसेना दिवसस्य अवसरे गुवाहाटी नगरस्य लाचित घट्टे भव्या प्रदर्शनी गतदिने समायोजितं गता। अनुक्रमं तावत् राफेल सुखोई 30 MKI मिराज तेजस सदृशानां योद्धृविमानानाम् अद्भुतोड्डयनक्षमता प्रदर्शितं गता। वायुसेनायाः एतानि योद्धृविमानानि गुवाहाटी, तेजपुर, जोरहाट, चाबुआ, हासीमारा, बागडोगरा, पनागरह इत्येतेभ्यः विमानस्थात्रेभ्यः सञ्चालितानि अभवन्। अत्रावधौ प्रभूतसंख्यायां स्थानीयजनाः, छात्राः, वायुसेनायाः पूर्वसैनिकाः च समुपस्थिताः अभवन्। संयुक्तराष्ट्र सुरक्षा परिषद सीरिया देशस्य राष्ट्रपतिं तस्य प्रशासनस्य सदस्यान् च आलक्ष्य प्रवृत्तान् प्रतिबन्धान् अपसारयितुं संयुक्तराज्यामेरिकीयं प्रस्तावविशेषम् अचिरादेव अनुमोदितवती। ऐतिहासिकः निर्णयः एषः तदा समागतः यदा संयुक्तराज्यामेरिकीयं राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतं सम्मिलितुं व्हाइट हाउस इत्यत्र गन्तुं सीरिया देशस्य राष्ट्रपतिः सिद्धः अस्ति। संयुक्तराष्ट्रमञ्चे संयुक्तराज्यामेरिका देशस्य राजदूतः माइक वॉल्ट्स इत्यसौ एतस्मिन् विषये विशिष्य उक्तवान् यत् निर्णयः एषः सीरिया देशार्थं नूतनयुगस्य समारम्भः इव अस्ति इति। 47-1920 परं प्रथमवारं सीरिया देशस्य राष्ट्रपतिः वाशिंग्टन नगरं प्रति गतः स्यात् इति ऐतिहासिकविषयः अवधानयोग्यतां भजते। क्रिकेट वार्तायां क्रिकेट क्रीडायाः इतिहासे नवं कीर्तिमानं रचितं गतम्। एतस्मिन् क्रमे तावत् फर्स्ट क्लास क्रिकेट इति स्पर्धाक्रमे आकाश चौधरी अनुक्रमं 8 षट्कम् अर्जितवान्। एतेन सहैव 11 कन्दुकेषु अर्धशतकं समर्ज्य नवम अधिमानम् असौ स्थापितवान्। एतेन सहैव वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।